काले वयं चैतन्य आदितीचे न मिलित्वान्तः यदि श्वः अवकाशः अस्ति तर्हि भवन्तः मिलिष्यन्ति वा? वयं सर्वे गमिष्यामः। नमस्ते आदिति, त्वं कुत्र अस्ति? अहं छात्रावासे अस्ति। किमर्थं पृच्छसि? चैतन्य कुत्र अस्ति? अहं न जानामि, परन्तु सः छात्रावासे भविष्यति। भवत्याः कृते आश्चर्यमस्ति तर्हि समीपमुद्यानम् आगच्छन्तु। त्वम् आगच्छसि वा? कृपया आगच्छतु। सम्यक्, अहं चैतन्येन सह आगमिष्यामि। अहो, अद्य भवन्तः सर्वे किमर्थम् आगच्छन्ति? किमपि कार्यार्थं न, वयम् अत्र सहस्तः आगच्छामः। किमर्थं निस्तेजम् अनुभवसि आदिति? अहो, सा स्वास्थ्या नास्ति। किं भवति? क अभवत्? आवां 2-3 दिनानि पूर्वं ब्रह्मगिरिपर्वते गतवन्तः। सहसा वर्षायां सिक्ता अभवम्। अतः अहं शीतं कृतवती। ते दिनतः मां शान्तिः अस्ति, सुधापि नास्ति। अहं तां वैद्यस्य समीपं गच्छतु इति उक्तवान्, परन्तु सा न कृतवती। अहो, अहं मन्ये वर्षा ऋतुः अस्ति, भवती बलं न्यूनम् अस्ति, अतः भवती श्रान्तः। एतस्मिन् च काले वायोः प्रकोपः अस्ति, अतः भवत्या अग्निः दुर्बलः अस्ति, अतः क्षुधा अपि न भवति। साधु, अहम् अस्य विषये किं कर्तुं शक्नोमि? मा भयं करो, सम्यक् आहारविहारं कृत्वा भवती स्वस्था भविष्यति। यदि तस्याः आहारविहारं कर्तव्यं भवति तर्हि कुशलं वा? मुख्यतः त्वं यव गोधूम च घृत मधु इत्यादीनां सेवनं कुरु। आम्ललवणानि च उष्णभोजनानि च कुरु। तत्पश्चात् उष्णवस्त्रे धारयित्वा उष्णस्थाने तिष्ठेत्। अहम् एतत् करिष्यामि। सत्यस्य अनुसरणं कर्तव्यं, परन्तु किं न कर्तव्यम् इति अपि अवगन्तुं वा? त्वं बहु मधुरं भोजनं न खादितुम् इच्छसि। वर्षाजलं, शीतजलं, शीतवायुतः कतिपयान् दिनानि दूरं तिष्ठेत्। अहं सर्वं करिष्यामि। शीघ्रं स्वस्थ भवतु। अस्माकम् आयुर्वेदः वर्णितः उपचाराः कियत् सुलभाः सन्ति, तथापि तस्य दुष्प्रभावं नास्ति। आम्।